उमा अक्षरमालास्तोत्रम्। अक्षरं वाक्पतातीतं रुच्छराजनिबाननं रक्षताद्वामहन किञ्चिदुच्चवाहनमोहनम्। आकाशकेशमहिषीम् आकारविजितोर्वशीम् आशाहि जनधेयाम् आशापालार्चितां नुमः। इन्द्रप्रभृतिगीर्वाण वन्दिताङ्घ्रिकुशेरया चन्द्रस्तनन्दया पीडजया विजतेतराम् ईश्वरीं सर्वभूतानां कः शिवां स्तोतुमीश्वरः। चतुर्भिरसदमेतो न वदनैरुत बाहुभिः उमा नाम दिमा भामा वामा श्यामा विमानमा विमानमान्यमाया मा भीमा रामानुमातु मा। गुरुं तं दक्षिणं मातुः स्मरामि निजमासनं यस्मादहं परिभ्रष्टं कल्की भूभुवनं गतः। ऋषीणां चक्षुषो ज्योतिः बाला शैलस्य चक्षुषः हरस्य चक्षुषः कान्ता मातो मा मम चक्षुषः। ऋकारं वेष्टितं द्वाभ्यां नाम्यामुभयतो दिशम् आकारो वा क्षमः पातु स चन्द्रेण वतंसितः। ऋकारः शीतला पाङ्गि ककारेणैव सर्वदा शिष्ट एव त्वया गौरी मेरुधन्वा प्रयुज्यये। लुकारम्ब त्वया बाल्ये कलभाषिणि भाषितः न चेदयम सन्वर्णो गृह्णते कथमागमे। येनष्टनन्दयालोकम् एकान्तालोचनामृतम् एकं न नायक दृशोर्भाग्यं विजयेतेतराम्। ऐश्वर्यं कः पुमानीष्टे गिरिजायाः प्रभाषितुं चामरग्राहिणी यस्याः स्वयमम्भोजवासिनी। ओङ्कार इव सर्वस्य हीङ्कारस्तव वाचकः। अनयोरम्बिके भेदं यो न वेदे स वेदना। औदार्ये देवता धेनुः सौन्दर्ये मणिपुत्रिका स्वयं शक्तिर्नगसुता त्रिलोकी राज्यमर्हति। अंसयोर्विनीतं सम्यगुन्नतं कुचुकम्बयोः अमृतं शङ्करदृशोः परं जयति दैवतम्। अह कुण्ठितो भववद्येषु तेषु दर्शितविक्रमा यातु दानेषु भीमेषु पातु वो भीमभामिनी। कमलासुतेन यत्रात् कृतानि शृङ्गारतन्त्रसूत्राणि स्तोकान्यपि बहुलार्थान्य गजाहसितानि पान्तु त्वाम्। कं भवति भूर्भवति पवनो भवति हुताशनो भवति सलिलं च देवी भवति भवतीं हित्वा न किञ्चिदपि। गणपतये स्तनघटयोः पदकमले सप्तलोकभक्तेत्यः। अधरमर्णो त्रिपुरजिते ददासि पीयूषमम्बत्वं गणमतिदायकवेणी वाणीपतिमुख्यदेवता विनुता। पुररि पुपार्निगृहीति पूर्णं विददातु मे कामं। दत्त्वं बाध्यस्य लिपो मातः केनापि लिङ्गभेदेन त्वद्रूपता पुरारेस्तदभावे तु द्वयोरैक्यं। चञ्चलविशालनयना तुङ्गकुचा चञ्चरी कनीलकचा पञ्चमुखस्य पुरन्द्री जगर्तोऽहं संशयं हरतु। छत्रग्रहणनियोज्या दशशतनेत्रस्य भामिनी यस्याः तस्याश्चरणमुमाया भवातपे क्लिशयतां छत्रं। जम्बुकनायक नयनज्योत्स्नेयं रङ्गशायिनो भगिनी अखिलानमण्डा नामाधिराज्ञी विजयते चण्डी। जट्कृतिं करोति चेन्मत्तषट्पदावली यन्मुखाम्बुजन्मना सुगन्धिना निमन्त्रिता। कर्णकुन्तलभ्रमाद्भवेन नैव धार्यते शैलशक्रपुत्रिका धुनोतु सा मम भ्रमं। नमन्नाः सम्प्रोक्ता चपकटताख्येषु गौरीवर्गेषु उत्तमसंज्ञाः प्राज्ञैः नरवर्गे तु त्वदङ्घ्रिरताः। डङ्कृतिमुखरि तत्क्रं सज्यं बाणसनं करे ददति देया माया शबरी शत्रुमयं तर्तुकामेन। टङ्गमपूर्वलक्ष्म्या प्रहसन् प्रवदस्यलं तु वदनस्य परितो मुनिभिर्गीतः परिग्रहो दूर्जटेर्जयति। डमरुधरो भगवानपि गायति तस्या शुभं गुणव्रता तस्या शिखरिसुताया नाकृतपुण्यो भवेद्वन्दी। डक्कादिवाद्यहस्तप्रमथ समाराधितश्रवणयुग्मा शुभ्रकिरणार्धमौलेः शुद्धान्तविलासिनी जयति। टनगात्वर्ते चतुरो नाथो यस्या रङ्गिणी धारे। अगपुरुहूतसुता स करोतु मे मानसे नटनं। तनुकान्तिविजितकनकाः तरणिः संसार घोरजलराशेः। तरुणारुणामचरणा तनोतु मे गिरिसुता क्षेमं। यस्येव यस्य नास्ति प्रारम्भो येन न द्वितीयत्वं तस्य गृणात्य चरता यस्मिन्नपि तन्मोहो जयति। दरहसितद्विगुणीकृतमुखकान्तिर्जयति पुरजितः कान्ता। नयनोन्मेषविलासो यस्याः सकलानि भुवनानि धरणीधरस्य दुहिता धरणीधरवासिनो वधूर्दयिता। धरणीविटस्य भगिनी धरणी मेतामुमा पातु न गजे पायं पायं लावण्यसुधां त्वदीयगात्रस्य नयनाञ्जलिना शूली बभूव मृत्युञ्जयो मन्ये। प्रतिरुग्दृष्टिरुग्रो युवराजोऽयं सदा मदोपेतः तव राज्ञि न करुणा चेद् भुवनस्य कथं शुभं भवतु फलितं ममाम्ब सुकृतं काले नैतावता न सन्देहः। यद्भवदीयं स्तोत्रं पवित्रमीशानि रचयामि बलिर्भिर्निपीडयमानान् बलान् पातुं गृहीतजननाय बलमम्ब देहि मह्यं बलिमेतत् कल्पयामि मनः। भवदीयस्य महेश्वरि कटाक्षणनाम्नो नवस्य मेधस्य प्रावृषमहमाशङ्के करुणां कल्याणतोयमुचः। मतिरहितस्तुवसि त्वं यं कञ्चन धनपिशाचिकाविष्टम् इष्टं च नैव लभसे पश्य जगन्मातरं स्तुत्वा यमिनां स्मर्तुं योग्यं निगमागमवाक्यसञ्चैर्मृग्यं मूर्तं लोचनभाग्यं पुरामरेर्जयति नीपवने। रथचरणपाणिभगिनी दानवदमनि नवद्विपञ्चमनि भुवनत्रयस्य जननी विद्ये धरणीधरे जयति। ललनाजनप्रकाण्ड कलनादपरास्तबालकलकण्ठं पुरवैरिणः कलत्रं मुरवैरिसमर्चितभजं रे बन्धमुपादकमलं नित्यनिन्दमिदं सङ्घकारणसदनं वयसि सकलेऽप्यतीते नयसि मुदा भुक्त किं कालं। शाम्बरशास्त्रवकलत्र पदमित्र महो महो धन्यः भूमण्डले विशाले सदृशः पुरुषो मया कोऽन्यः। षड्धनस्य सवित्री षण्णां हन्त्री मनः सपत्राणां षड्भिर्गम्यं मार्गैर्मृगस्य पुरन्द्रिकास्थानं सर्वत्र सङ्गमुक्तो गर्ववियुक्तः स्वतन्त्रसञ्चारः। निर्वर्णयन् कदा वा शर्ववधूधाम विहरामि हरिमुखवन्दितचरणा हरिणाङ्कमदापहास्य रजीवा। हरिणस्तनन्दयाक्षि हरिनायकवाहना जयति क्षत्रियान्तकारिणः प्रसूत्वमेव केवलं नापकापि यत्कला ममापि मातृतामगात्। दुष्टलोकमारिणी नृसिंहशक्तिरूपिणी दुर्जटेर्वधूटिका दुनोतु सा मदापदम्।